शिवसिद्ध्यायुक्तो यदि भवति सिक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतः स्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणम्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। तनीयां सुं तव चरणपङ्केरुहभवं विरिञ्चिं सञ्चिन्वन् विरचयति लोकानविकलं वहच्चेनं सौरिः कदमपि सहस्रेण शिरसां हरसञ्चुध्ययनं भजति बसितो दोलनविधिम्। अविद्यानामन्ता स्तिमिरमिहिरद्वीपनगरी जडानां चैतन्या स्तबकमकरन्दश्रुतिजरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलदौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति। पदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभित्यभिनया भयात्रातुं दातुं फलमपि च वाञ्छासमधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ। हरिस्वामाराध्या प्रणतजन सौभाग्यजननीं पुरानारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनयनलेशेन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय जगता। धनुपौष्पं मौर्वी मधुकरमयी पञ्चविसिकाः वसन्तः सामन्तो मलयमरुदायोधनरतः तदापेकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गाते लब्ध्वा जगदिदमनङ्गो विजयते। क्वणत्काञ्चीदामा करिकलभकुम्भस्तननता परीक्षीणा मध्ये परिणतशरचन्द्रवदना धनुर्बाणान् पाशं शृणिमपि ददाना करतले पुरस्तादास्तां नः पुरमदितुराहो पुरिशिका। सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपो पवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरीम्। महीमूलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वादिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपतं सहस्रारे पद्मे सहरहसि पच्चा विहरसे। सुधाधारसारै चरणयुगलान्तर्विगलितै प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्यां स्वां भूमिं भुजगनिभमध्युष्टवलयं स्वमात्मानां कृत्वा स्वपिशिकुलकुण्डे कुहरिणी। चतुर्भिः श्रीकण्ठै शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोर्नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलासत्रिवलया
त्रिरेकाभिः सार्धं तव शरणकोणाः परिणतः त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरञ्चि प्रभुतयः यदालोक्योत्सुक्यात् अमरललना यान्ति मनसा तपोभिदृष्पापा अपि गिरिससायुज्य पदवीम् नरं वर्षीयांसं नयनविरसं नर्मसुजडं तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणीबन्धः कुचकलसविस्रस्तसिचयाः हठात्तृट्यत्काञ्चो विगलितदुकूला युवतयः शितौ षट्पञ्चाशद्विसमधिकपञ्चाशदुदके हुतासे द्वाषष्टिः चतुरधिकपञ्चाशदनिले दिवि द्विष्टस्त्रिंशन् मनसि च चतुष्षष्टिरिति ये मयूकास्तेषामप्युमरि तव पादाम्बुजयुगम् शरज्योत्स्नाशुद्धां शशियुतजटाजूटमकुटां वरत्रसत्राणा स्फटिकघटिका पुस्तककरां सकृन्नत्वा नत्वा कदमिव सतां सन्निधदते मधुक्षीरद्राक्षा मधुरिमधुरीणः पणितयः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवतीं विरञ्ची प्रेयस्या तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिर्विदधति सतां रञ्जनममी सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वसिन्यात्याभिस्वां सहजननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तनोच्छायाभिस्ते तरुणतरणी श्रीसरणिभिः दिवं सर्वामुर्वी अरुणिमनिमग्नानां स्मरति यः भवं तस्य त्रस्या वनहरिणशालीननयनाः सहोर्वस्यावस्याः कति कति न गीर्वाणगणिकः मुखं बिन्दुं कृत्वा कुचयुगमदस्तस्य सदतो हरार्धां ध्यायेद्यो हरमहिषिते मन्मदकलां ससज्ज संक्षोभं नयति वनिता इच्छिति लघु त्रिलोकीमप्यासु भ्रमयति रवीन्द्रस्तनयुगाम् किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृदित्वा मादत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्तादिपैव ज्वरप्लुष्टां दृष्ट्या सुखयति सुधाधारशिरया तटिल्लेका तन्वीं तपनससि वैश्वानरमयीं निषण्णां षण्णामाप्युमरिकमलानां तव कलां महापद्माटव्यां मृदितमलमायेन मम सा महन्तः पश्यन्तो ददति परमाह्लादलहरी
भवानी त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वमिति यः तदैव त्वं तस्मै दिशस निज सायुज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदाम् त्वया वृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्थं शम्भो रपरमपि शङ्के वृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटम् जगस्तुते दाता हरिरवति रुद्रक्षपयते तिरस्कुर्वन्नेतत् त्वमपि वपुरीशस्थिरयति सदा पूर्वः सर्वं तदिदमः गृह्णाति शिवः तवाज्ञामालम्ब्य क्षणचलितयो भूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तदा हि त्वत्पादो वहनमणिपीठस्य निकटे स्थिता हि ते सस्वन् मुकुलितकरों तस्य मकुटः विरिञ्चिः पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशङ्कीनाशो भजति धनदो याति निधनं वितन्द्री माहेन्द्री विततिरपि सम्मीलतदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पशिल्पं सकलमपि मुद्रा विरचना घतिप्रादिक्षिण्या क्रमणमसनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्याया स्तवभवतु यन्मे विलसितम् सुधामप्यस्वाद्या प्रतिभयजरामृत्युहरिणीं विपद्यन्ते विश्वे निदिशतमकाद्यादिविशदः कराळं यक्ष्वेळं कवलितवतः कालकलना न शम्भोस्तन्मूलं तव जननि ताटङ्कमहिमा किरीटं वैरिञ्चं परिहरपुरः कैटभविदः कठोरे कोटीरे स्खलसिजहि जम्बारिमकुटं प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनं भवस्य भूतानि तव परिजनोक्तिर्विजयते स्वदेहो भूताभिर्गुणिविरणिमाध्याभिरभितो निषेवे नित्ये त्वामहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयनसमृद्ध्यं तृणयतो महासंवर्ताग्नि विरचयति नीराजनविधिम् चतुष्टष्ट्यातन्त्रै सकलमतिसन्धाय भुवनं स्थितस्तस्तसिद्धि प्रसवपरतन्त्रै पशुपतिः पुनस्त्वन्निर्बन्धात् अखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदिदम् शिवशक्ति कामः क्षितिरधरविशीतकिरणः स्मरोऽहं सशक्ति
विग्रह सदनु च परामारहरयः हमीहृल्लेकापि शिश्रुविरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननी नामावयवताम् स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनो निधायैके नित्ये निरवधि महाभोगरसिकः भजन्ति त्वां चिन्तामणि गुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुतिशतैः शरीरत्वं शम्भो शशिमिहिरिवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनगम् अतः शेषशेषी जयमुभयसाधारणतया सितसम्बन्धो वां समरसपरानन्दपरयोः मनस्त्वं यो मत्वं मरुदसि मरुस्तारदिरसि त्वमापस्वं भूमि स्वैपरिणतायं नहि परं त्वमेव स्वात्मानां परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवतिभावेन बिभृशे तवाज्ञाचक्रस्तं तपनशशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिळतापास्वां परचिता हेमाराध्यान् भक्त्या रविशशिशुचीनामविषये निरालोके लोके निवसति हि बालोकभुवने विशुद्धौ ते शुद्धा स्फटिकविशदं व्योमजनकं शिवं सेवे देवीमपि शिवसमानव्यवसितां ययोकाञ्चायाञ्चा शशिकिरणसारूप्यशरणे विदूतान्तद्वान्ता विलसति चकोरीव जगति समोन्मीलत्संवित् कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापष्टादश गुणितविद्या परिणतिः यदा दत्ते दोषात् गुणमखिलमद्वयः पयैव तव स्वादिष्टाने उत वहमधिष्ठाय निरतं तमीडे संवर्तं जननी महतीं तां च समयां यदा लोके लोकान् दहति महती क्रोधकलिते त्रयार्धाय दृष्टि शिशिरमुपचारं रचयति तटीत्वं त्वं सक्त्वा तिमिरपरिपन्दिस्फुरणया स्फुरन्नानारत्ना भरणपरिणदेन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षं तं हरमिहिरतप्तं त्रिभुवनम् तवाधारे मूले सहसमयाय लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्या मुदयविधिमुद्दिश्य दयया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदम् गतैर्माणिक्यत्वं गगनभणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छाया
చరణసబలం చంద్రశకలం ధనుస్సౌనాశీరం కిమితి న నిబధ్నాతి దిశణాం ధునోతు ధ్వాంతం న స్థులితదళితేందీవరవనం ఘనస్నిగ్ధశ్లక్ష్ణం చికురనికురుంబం తవ శివే యదీయం సౌరభ్యం సహజముపలబ్ధుం సుమనసో వసంత్యస్మిన్మన్యే బలమదనవాటే విటపినా తనోతు క్షేమం న స్తవవదన సౌందర్యలహరీ పరివాహ శ్రోత సరణిరివ సీమంత సరణిః వహంతి సింధూరం ప్రబల కబరీ భారతిమిరా ద్విషామృందైర్బందీ కృతమివ నవీనార్కకిరణం అరాళై స్వాభావ్య దళికలసశ్రీబిరలకైః పరీతం తే వక్త్రం పరిహసతి పంకేరుహరుచిం దరస్మేరే యస్మిన్ దశనరుచి కింజల్కరుచిరే సుగంధౌ మాద్యంతి స్మరదహన చక్షుర్మధులిహా లలాటం లావణ్యా ద్యుతివిమలమాభాతి తవ యద్వితీయం తన్మన్యే మకుటఘటితం చంద్రశకలం విపర్యాసన్యాసాదో భయమపి సంభూయ చమిదః సుధాలేపస్యూతిః పరిణమతిరాకాహిమకరః భ్రువౌ భుగ్నే కించిద్ భువనభయభంగవ్యసనిని త్వదీయే నేత్రాభ్యాం మధుకరరుచిభ్యాం ధృతగుణం ధనుర్మన్యే సవ్యే తరకరగృహీతం రతిపతేః ప్రకోష్ఠే ముష్టౌ చ స్థగయతి నిగూఢాంతరము మే అహం స్యూతే సవ్యం తవ నయనమార్కాత్మకతయా ప్రియా మాం వామంతే సృజతి రజనీనాయకతయా తృతీయా తే దృష్టి దరదళిత హేమాంబుజరుచి సమాదత్తే సంధ్యాం దివస నిశయోరంతరచరీ విశాల కళ్యాణి స్ఫుటరుచిరయోధ్యా కువలయై కృపాదారాధార కిమపి మధురా భోగవతికా అవంతి దృష్టిస్తే బహునగర విస్తార విజయా ధ్రువం తత్తన్నామా వ్యవహరణ యోగ్యా విజయతే కవీనాం సందర్భా స్తబకమకరందైకరసికం కటాక్షవ్యాక్షేప భ్రమరకలభౌ కర్ణయుగళం అముంచంతో దృష్ట్వా తవ నవరసాస్వాదతరళౌ అసూయా సంసర్గ దళికనయనం కించిదరుణం